जय श्री कुल देवता। पुरुषोत्तम मास में श्री हरि की कृपा शीघ्र प्राप्त करने हेतु इस दिव्य पुरुषोत्तम माला स्तोत्र का श्रवण अवश्य करें। मान्यता है कि पुरुषोत्तम मास में भक्ति भाव से किए गए इस स्तोत्र के 11 पाठ से मन की अशांति दूर होती है, रुके कार्य बनने लगते हैं और घर में सुख शांति व सकारात्मकता का वास होता है तथा धन संपत्ति में वृद्धि होती है। तो आइए प्रारंभ करते हैं इस दिव्य पाठ को। श्री पुरुषोत्तम माला स्तोत्रम। श्री कृष्णं कमलाकांतं पुरुषोत्तममीश्वरं परमानंदरूपं तं वंदे भक्तार्थसिद्धये। वनमालावृतं देवं पीताम्बरविभूषितं राधासहित गोविन्दं वंदे वृन्दावनेश्वरं। शङ्खचक्रगदापद्मा धारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं। यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं। भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं। गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं। नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं। संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम्। इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः। श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं परमानन्दरूपं तं वन्दे भक्तार्थसिद्धये। वनमालावृतं देवं पीताम्बरविभूषितं राधासहित गोविन्दं वन्दे वृन्दावनेश्वरं। शङ्खचक्रगदापद्मा धारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं। यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं। भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं। गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं। नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं। संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम्। इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः। श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं परमानन्दरूपं तं
वन्दे भक्तार्थसिद्धये वनमालावृतं देवं पीताम्बरविभूषितं राधासहितगोविन्दं वन्दे वृन्दावनेश्वरं शङ्खचक्रगदापद्मा धारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम् इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं परमानन्दरूपं तं वन्दे भक्तार्थसिद्धये वनमालावृतं देवं पीताम्बरविभूषितं राधासहितगोविन्दं वन्दे वृन्दावनेश्वरं शङ्खचक्रगदापद्मा धारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम् इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं परमानन्दरूपं तं वन्दे भक्तार्थसिद्धये वनमालावृतं देवं पीताम्बरविभूषितं राधासहितगोविन्दं वन्दे वृन्दावनेश्वरं शङ्खचक्रगदापद्मा धारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं
गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम् इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं परमानन्दरूपं तं वन्दे भक्तार्थसिद्धये वनमालावृतं देवं पीताम्बरविभूषितं राधासहितगोविन्दं वन्दे वृन्दावनेश्वरं शङ्खचक्रगदापद्मधारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम् इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं परमानन्दरूपं तं वन्दे भक्तार्थसिद्धये वनमालावृतं देवं पीताम्बरविभूषितं राधासहितगोविन्दं वन्दे वृन्दावनेश्वरं शङ्खचक्रगदापद्मधारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम् इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं
परमानन्दरूपं तं वन्दे भक्तार्थसिद्धये वनमालावृतं देवं पीताम्बरविभूषितं राधासहितगोविन्दं वन्दे वृन्दावनेश्वरं शङ्खचक्रगदापद्मधारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम् इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं परमानन्दरूपं तं वन्दे भक्तार्थसिद्धये वनमालावृतं देवं पीताम्बरविभूषितं राधासहितगोविन्दं वन्दे वृन्दावनेश्वरं शङ्खचक्रगदापद्मधारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम् इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं परमानन्दरूपं तं वन्दे भक्तार्थसिद्धये वनमालावृतं देवं पीताम्बरविभूषितं राधासहितगोविन्दं वन्दे वृन्दावनेश्वरं शङ्खचक्रगदापद्मधारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं
वन्दे विष्णुं सनातनं गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम् इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः श्रीकृष्णं कमलाकान्तं पुरुषोत्तममीश्वरं परमानन्दरूपं तं वन्दे भक्तार्थसिद्धये वनमालावृतं देवं पीताम्बरविभूषितं राधासहितगोविन्दं वन्दे वृन्दावनेश्वरं शङ्खचक्रगदापद्मधारिणं लोकनायकं सर्वरक्षाकरं देवं वन्दे नारायणं प्रभुं यस्य स्मरणमात्रेण भयशोकः प्रणश्यति पावनं सर्वलोकानां तं वन्दे पुरुषोत्तमं भक्तवत्सलमव्यक्तम् अचिन्त्यं विश्वभावनम् अनन्तकरुणासिन्धुं वन्दे विष्णुं सनातनं गोलोकाधिपतिं देवं गोपीमानसजीवनं रासमण्डलमध्यस्थं वन्दे राधापतिं हरिं नित्यवेदविदां वन्द्यं योगिधेयं निरञ्जनं सच्चिदानन्दरूपं तं भजेऽहं मधुसूदनं संसारार्णवतप्तानां शरण्यं शरणागतं दीनबन्धुं दयासारं वन्दे श्रीपतिमव्ययम् इदं पुण्यतमं स्तोत्रं पुरुषोत्तमनिर्मितं भक्त्या यः पठते नित्यं हरिभक्तिं लभे सः श्रीपुरुषोत्तममाला स्तोत्रम् श्रीपुरुषोत्तमदेवार्पणमस्तु।